கற்பகவல்லியம் கற்பூர சோம சம்யுக்தம் தாம்பூலம் பிரச்சனம் தாம்பூலஞ்ச மகாநைவேத்தியம் கற்பூர நீராஞ்சனம் தரிசயாமி. நமோ வருணாதபதே நம. கற்பூர நீராஞ்சனம் தரிசயாமி. நீர்ஜானந்த ரக்ஷாம் தாரயாமி. நமோ வருணாதபதே நம. சதுரோ பிரம்மாணு வருணஜபம் மத்திய கரிஷே यदिक्राविणोकार्षं श्रोशवाजिनः सुरविनोमुकारत्प्रणायकं शिदार्षद् अभोगिट्टामयभवस्तान ऊर्जेन साधनः महेरणाय शुक्षे यो वस्वदमोरसः तस्य बाधीयते घनः उचितीरिव मातरः तस्मा अरङ्कमामवो यशक्रियाय चिन्वत अभोजनेदाचनः। ॐ भोर्भुवस्वरम् ॐ भोर्भुवस्वरम् ॐ भोर्भुवस्वरं तच्छं जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरसुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगादभिषं तन्नो अस्तु चञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। वरुणाय नमः। सकलतीर्थ अधिपतये नमः। पुण्यागं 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 वाचयिष्ये। पुण्यागं भवन्तो ब्रुवन्तो पुण्यागं भवन्तो ब्रुवन्तो पुण्यागं भवन्तो ब्रुवन्तो। स्थलशुद्धिकर्मणे आत्मशुद्धिकर्मणे सर्वद्रव्य उपकरणशुद्धिकर्मणे च स्वस्ति भवन्तो ब्रुवन्तो। वृद्धिः समृद्धिरस्तु प्रजापतिः प्रियतां शान्तिरस्तु पुष्टिरस्तु दुष्टिरस्तु अविघ्नमस्तु आरोग्यमस्तु यत्पापं प्रतिगतमस्तु सर्वशोभनं भवतु तथैव इति प्रतिप्रूयो। नमो वरुणं सकलतीर्थाधिपतिं पुण्यागं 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 वाचयिष्ये। पुण्यागं भवन्तो ब्रुवन्तो पुण्यागं भवन्तो ब्रुवन्तो पुण्यागं भवन्तो ब्रुवन्तो। नमो वरुणं सकलतीर्थाधिपतिं यथास्थानं प्रस्थापयामि शोभनाध्यक्षमाय पुनः आगमनाय च।